नत्वा सरस्वतीं देवीं सदां वन्द्यां करोम्यां पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। श्री गणेशाय नमः, सरस्वत्यै नमः, भगवत्यै नमः, पाणिनये नमः। ओम श्री गुरुभ्यो नमः। अथ हल संधि। आज हामी हल संधिमा छौँ। स्तोः श्चुना श्चुः सकार तवर्गयोः सकार चवर्गाभ्यां योगे सकार चवर्गौ स्तः रामस्येते रामश्चिनोति सच्चित् सारङ्गिञ्जय सात् परस्य तवर्गस्य श्चुत्वं न स्यात्। विष्णः प्रश्नः श्टुना श्टुः स्तोः श्टुना योगे श्टुः स्यात्। रामस्षष्ठः रामस्टिकते पेष्टा तट्टिका चक्रेण्डः गसे न पदान्तात् टोरणा पदान्तात् टवर्गात् परस्या नामः स्तोः श्टुर्न स्यात्। षट् सन्तः षट्ते पदान्तात् किम् इट्टे टोः किं सर्पिष्टमम् अनाम्नवति नगरीणामिति वाच्यं शरणां शरणवति शरणनगर्यः तोहोसि नष्टुत्वं संषष्ठः जलां जसोन्ते पदान्ते जलां जसः स्युः वागीशः यरो नुनासिके नुनासिको वा यरः पदान्तस्यानुनासिके परे नुनासिको वा स्यात्। एतन्मुरारी एतद्मुरारी प्रत्ययभाषायां नित्यं तन्मात्रं चिन्मयं तोर्लि तवर्गस्य लकारे परे परसवर्णः तल्लयः विद्वान् लिखति नस्यानुनासिको लः उदः स्था स्तम्भोः पूर्वस्य उदः परयोः स्था स्तम्भोः पूर्वसवर्णः तस्मादित्युत्तरस्य। पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण व्यवहितस्य परस्य ज्ञेयम् आदेः परस्य यद्विहितं तत्तस्यादिर्बोध्यम् इति शस्यतः। झरो झरि सवर्णे अलः परस्य झरो वा लोपः सवर्णे झरि खरि च खरि जलां चरः स्युः इत्युदोदस्यतः उत्थानम् उत्तम्बनं जयो होन्यतरस्यां जयः परस्य हस्य वा पूर्वसवर्णः नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गचतुर्थः वाग्घरिः वाग्हरिः षष्ठोटी जयः परस्य शस्य छो वाटी तद् शिव इत्यत्र दस्य श्चुत्वेन जकारे कृते खरिचेति जकारस्य चकारः तच्छिवः तच् शिवः छत्वममिति वाच्यं तच्छ्लोकेन मोनुस्वारः मान्तस्य पदस्यानुस्वारो हलि हरिं वन्दे नश्चापदान्तस्य झलि नस्य मस्य चापदान्तस्य झल्यनुस्वारः यशांसि आक्रम्स्यते झलि किं मन्यते अनुस्वारस्य यै परसवर्णः स्पष्टं शान्तः वापदान्तस्य त्वं करोषि मोराजि समः क्वौ क्विबन्ते राजतौ परे समूमस्य म एव स्यात् सम्राट् हेम परे वा म परे हकारे परे मस्य मो वा किं मलयति यवल परे यवला वा के ह्यः किं ह्यः यवल परे यवला वा किं ह्यः किं ह्वलयति किं ह्लादयति न परे नः न परे हकारे मस्य नो वा किन हनुते आद्यन्तौ टकितौ टित्कितौ यस्योक्तौ तस्य क्रमादाद्यन्तावयवौ स्तः ङणोः कुक्टुक्सरि वास्तः चयो द्वितीयासरि पौष्करसादेरिति वाच्यं प्राङ् षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः सुगण्ठ षष्ठः सुगण्ठ षष्ठः सुगणषष्ठः डः सिधुट् डात्परस्य सस्य धुड्वा षटत् सन्तः षट् सन्तः नश्च नान्तात् परस्य सस्य धुड्वा सन्तसः सीतुक् पदान्तस्य नस्य से परे तुग्वा संछम्बु सैच्छम्बु सैच्छम्बु संशम्बु ngamo रस्वादिचि ngमड नित्यं रस्वात् परो योगं तदन्तं यत्पदं तस्मात् परस्याचो ngमुट् प्रत्यगात्मा सुगणीशः सन्नच्युतः समः सूटि समोरुः सूटि अत्रानुनासिकः पूर्वस्य तु वा अत्र रू प्रकरणे रोः पूर्वस्यानुनासिको वा अनुनासिकात् परोनुस्वारः अनुनासिकं विहाय रोः पूर्वस्मात् परोनुस्वारागमः खरवसानैर्विसर्जनीयः खरि अवसाने च पदान्तस्य रेफस्य विसर्गः सम्पुङ्कानां सो वक्तव्यः संस्कर्ता पुमः खय्यं परे अम्परे खै पुमोरुः पुंस्कोकिलः नश्छव्य प्रशान् अम्परे छवि नान्तस्य पदस्य रुः न तु प्रशान् शब्दस्य विसर्जनीयस्य च खरि चक्रेस्त्रायस्व अप्रशान् किं प्रशान् तनोति पदस्येति किं हन्ति नृन् पे नृन् इत्यस्य रुर्वापे कुपो अः क अः पौच कवर्गे पवर्गे च विसर्गस्य अः क अः पौस्तः चाद् विसर्गः
नृं पाहि नृं पाहि नृं पाहि नृं पाहि नृं पाहि तस्य परमां रेडितं द्विरुक्तस्य परमां रेडितं स्यात् कानां रेडिते कान्नकारस्य रुः स्यादां रेडिते कांस्कान् कांस्कान् छे च ह्रस्व से छेतु शिवच्छाया पदान्ताद्वा दीर्घात् पदान्तात् छे तुग्वा लक्ष्मी छाया इति हल संधिः। ओम।